नित्यम् आयुष्कामावतुशुद्धौ प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णलिङ्गाक्षं भगवद्गं चतुर्भगं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं रुद्रवर्णं तथाष्टमं नवमं भावचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैकानि नामानि दशं धुनियो कठोर्नरः न तु विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रां मोक्षार्थे लभते गतिं जपेद्गणपतिस्तोत्रं षड्गुणनाशोत्फलं लभेत् शम्भत्सरोगसिद्धिं च लभते मातृसंशयः श्रीगणपतये नमः। धर्मानुधर्मान्य